हे भोलेनाथ, जिसके जीवन में आपके चरणों की शरण है, उसका भाग्य स्वयं जाग उठता है। आपकी कृपा से ही तो नित्य धन, धान्य, संतति और सौभाग्य की वर्षा होती है। सुनिए शिव स्तुति की यह चमत्कारी पंक्ति, जो हर शिव भक्त के जीवन में उन्नति का वरदान लाती है। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धन धान्य कलत्र पुत्र सौभाग्य संपद धिकास्त इहैव लोके। नित्यं प्रवृद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त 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 इहैव लोके। नित्यं नित्यं प्रवृद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। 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 नित्यं नित्यं प्रवृद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। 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 नित्यं नित्यं प्रवृद्ध धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। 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 यदि आप चाहते हैं कि आपके जीवन में कभी कमी न हो, धन हो, परिवार में सुख हो, संतान हो, वैभव हो, तो इस मंत्र को अपने हृदय से स्वीकार कीजिए। हर सोमवार और प्रदोष व्रत पर इस स्तोत्र का जाप करें और शिव की अपार कृपा को अपने जीवन में उतरते हुए देखें। अगर शिव ही आपका सहारा है तो इस वीडियो को एक लाइक दीजिए, कमेंट में हर हर महादेव लिखिए और दिव्य शक्तियाँ चैनल को अभी सब्सक्राइब कीजिए, क्योंकि यहाँ हर मंत्र आपकी रक्षा और उन्नति के लिए है।